नमो नमः। मम नाम मनस्वी नवनाथ अरुटे। मम कथा नाम चत्वारः मूर्खपण्डिताः। कस्मिंश्चित् ग्रामे चत्वारः स्नेहिताः आसन्। तेषु त्रयः शास्त्रेषु पारङ्गताः, परन्तु बुद्धिरहिताः। अपरः तु शास्त्रं किमपि न जानाति, परन्तु बुद्धिमान्। एकदा ते चिन्तितवन्तः, देशान्तरं गत्वा महाराजस्य पुरतः अस्माकं पाण्डित्यं प्रदर्श्य धनसम्पादनं करणीयम् इति। एवं चिन्तयित्वा ते देशान्तरं प्रस्थिताः। मार्गे ते एकस्य मृतसिंहहस्तिनं दृष्टवन्तः। तदा प्रथमोक्तवान्, भोः सुहृदः, अस्माकं विद्यायां परीक्षां कर्तुमेषः उत्तमः अवसरः। वयम् एतं मृतसिंहं जीवत्सहितं करवामिति। अनन्तरं स सिंहस्य अस्थिनि योग्येन क्रमेण योजितवान्। द्वितीयः तत्र रक्तमांसर्जमार्दिकं संयोजितवान्। तृतीयः यदा तस्य जीवनदानं कर्तुम् उद्युक्तः, तदा शस्त्रज्ञानरहितः चतुर्थः उक्तवान्, भोः, यदि एषः सिंहः जीवितः भवेत् तर्हि अस्मान् मारयेत्, अतः तस्य जीवनदानं न करणीयमिति। तदा तृतीयः, मूर्ख, मया अपि मम विद्यायाः परीक्षां करणी अस्ति, अतः अहं जीवनदानं करोमि एवमिति। तदा चतुर्थः, तर्हि भवान् एकक्षणं तिष्ठतु, अहम् आरोहमि एकं वृक्षम् इति उक्त्वा एकं वृक्षम् आरूढवान्। तृतीयस्य सिंहस्य जीवनदानं कृतवान्। तदा सजीवतां गतः सिंहः त्रीन् अपि पण्डितान् मारितवान्। तृप्त्या ततः निर्गतश्च। अनन्तरं चतुर्थः अवतीर्य वृक्षतः ग्रामम् आगतवान्। अतः पण्डिताः वदन्ति, विद्यायाः अपेक्षया बुद्धिः एवं गरीयसी इति। धन्यवादः।